सप्तचत्वारिंशः सर्गः अक्षकुमारवधः। सेनापतीन् पञ्चशतु प्रमापितान् हनूमता सानुचरान् सवाहनान् निशम्य राजा समरोद्धतोन्मुखम् कुमारमक्षम् प्रसमैक्षताग्रतः। स तस्य दृष्ट्यर्पण सम्प्रचोदितः प्रतापवान् काञ्चन चित्रकार्मुकः समुत्पपाताथ सदस्युदीरितो द्विजातिमुख्यैर्हविषेव पावकः। ततो महान् बालदिवाकरप्रभम् प्रतप्त जाम्बूनदजालसन्ततम् रथम् समास्थाय ययौ स वीर्यवान् महाहरिम् तम् प्रति नैऋतर्षभः। ततस्तपः सङ्ग्रह सञ्चयार्जितम् प्रतप्त जाम्बूनदजालशोभितम् पताकिनम् रत्नविभूषितध्वजम् मनोजवाष्टाश्ववरैः सुयोजितम् सुरासुराधृष्यमसङ्गचारिणम् रविप्रभम् व्योमचरम् समाहितम् सतूर्णमष्टासि निबद्धबन्धुरम् यथाक्रमावेशितशक्तितोमरम् विराजमानम् प्रतिपूर्णवस्तुना सहेमदाम्ना शशिसूर्यवर्चसा दिवाकराभम् रथमास्थितस्ततः स निर्जगामामरतुल्यविक्रमः। स पूरयन् खम् च महीं च साचलाम् तुरङ्गमातङ्गमहारथस्वनैः बलैः समेतैः सहितोरणस्थितम् समर्थमासीनमुपागमत्कपिम्। स तम् समासाद्य हरिम् हरिक्षणो युगान्तकालाग्निमिव प्रजाक्षये अवस्थितम् विस्मितजातसम्भ्रमः समैक्षताक्षो बहुमानचक्षुषा। स तस्य वेगम् च कपेर्महात्मनः पराक्रमम् चारिषु रावणात्मजः विचारयन् स्वम् च बलम् महाबलो युगक्षये सूर्य इवाभिवर्धते। स जातमन्युः प्रसमीक्ष्य विक्रमम् स्थिरम् स्थितः संयति दुर्निवारणम् समाहितात्मा हनुमन्तमाहवे प्रचोदयामास शरैस्त्रिभिः शितैः। ततः कपिम् तम् प्रसमीक्ष्य गर्वितम् जितश्रमम् शत्रुपराजयोर्जितम् अवैक्षताक्षः समुदीर्णमानसः स बाणपाणिप्रगृहीतकार्मुकः। स हेमनिष्काङ्गदचारुकुण्डलः समाससादाशु पराक्रमः कपिम् तयोर्बभूवाप्रतिमः समागमः सुरासुराणामपि सम्भ्रमप्रदः। ररास भूमिर्न ततापभानुमान् ववौ न वायुप्रचचाल चाचलः कपे कुमारस्य च वीक्षसंयुगम् ननाद चौद्यौरुदधिश्च चुक्षुभे। ततः स वीरः सुमुखान् पतत्रिणः सुवर्णपुङ्खान् सविषानिवोरगान् समाधिसंयोगविमोक्षतत्त्ववित् छरानथ त्रीन् कपिमूर्ध्न्यपातयते। स तैः शरैर्मूर्ध्नि समनिपातितैः क्षरन्नसृद्दिग्धविवृत्तलोचनः नवोतितादित्यनिभः शरांशुमान् व्यरोचतादित्य इवांशुमालिकः। ततः स पिङ्गाधिपमन्त्रिसत्तमः समीक्षतम् राजवरात्मजम् रणे उदग्रचित्तायुधचित्रकार्मुकम् जहर्ह चापूर्यत चाहवोन्मुखः। समन्दराग्रस्त इवांशुमालिको विवृद्धकोपो बलवीर्यसंयुतः कुमारमक्षम् सबलम् सवाहनम् ददाह नेत्राग्निमरीचिभिस्तदा। ततः स बाणासनचित्रकार्मुकः शरप्रवर्षो युधि राक्षसाम्बुदः शरान्मुमोचाशु हरीश्वराचले बलाहको वृष्टिमिवाचलोत्तमे।
ततस्कपिस्तं रणचण्डविक्रमं विवृद्ध तेजोबलवीर्यसञ्चयम् कुमारमक्षं प्रसमीक्ष्य संयुगे ननादहर्षाद्घनतुल्यनिस्वनः सबालभावाद्युधिवीर्यदर्पितः प्रवृद्धमन्युक्षतजोपमेक्षणः समाससादाप्रतिमं कपिं रणे गजो महाकूपमिवावृतं तृणैः स तेन बाणैः प्रसभं निपातितैः चकारनादं घननादनिस्वनः समुत्पपाताशु नभः समारुतिः भुजोरिविक्षेपणघोरदर्शनः समुत्पतन्तं समभिद्रवद्बलीतराक्षसानां प्रवरप्रतापवान् रथिरतिश्रेष्ठतमः किरं शरैः पयोधरैः शैलमिवाश्मवृष्टिभिः सताञ्चरांस्तस्य विमोक्षयन् कपिः चचारवीरपथि वायुसेविते शरान्तरे मारुतवद्विनिष्पतन् मनोजवः संयति चण्डविक्रमः तमात्तबाणासनमाहवोन्मुखम् खमास्तृणन्तं विविधैः शरोत्तमैः अवैक्षताक्षं बहुमानचक्षुषा जगामचिन्तां च समारुतात्मजः ततैः शरैर्भिन्नं भुजान्तरः कपिः कुमारवीर्येण महात्मना नदन् महाभुजः कर्म विशेषतत्त्ववित् विचिन्तयामास रणे पराक्रमम् अबालवद्बालदिवाकरप्रभः करोत्ययं कर्म महन्महाबलः न चास्य सर्वाहवकर्मशोभिनः प्रमापणे मे मतिरत्र जायते अयं महात्मा च महांश्च वीर्यतः समाहितश्चातिसहश्च संयुगे असंशयं कर्म गुणोदयादयं सनागयक्षैर्मुनिभिश्च पूजितः पराक्रमोत्साह विवृद्धमानसः समीक्षते मां प्रमुखागतस्थितः पराक्रमो ह्यस्य मनांसि कम्पयेत् सुरासुराणामपि शीघ्रगामिनः न खल्वयं नाभिभवेदुपेक्षितः पराक्रमो ह्यस्य रणे विवर्धते प्रमापणं त्वेव ममास्य रोचते न वर्धमानोऽग्निरुपेक्षितुं क्षमः इति प्रवेगं तु परस्य तर्कयन् स्वकर्मयोगं च विधाय वीर्यवान् चकारवेगं तु महाबलस्तदा मतिं च चक्रेस्य वधे महाकपिः स तस्य तानष्ट हयान् महाजवान् समाहितान् भारसहान् विवर्तने जघानवीरपथि वायुसेविते तलप्रहारैः पवनात्मजः कपिः ततस्तलेनाभिहतो महारथः स तस्य पिङ्गाधिपमन्त्रिनिर्जितः प्रभग्ननीडपरिमुक्तकूबरः पपात भूमौ हतवाजिरम्बरात् स तं परित्यज्य महारथो रथं सकार्मुकः खड्गधरः खमुत्पतन् ततोऽभियोगादृशिरुग्रवीर्यवान् विहाय देहं मरुतामिवालयम् ततः कपिस्तं विचरन्तमम्बरे पतत्रिराजा नीलसिद्धसेविते समेत्य तं मारुततुल्यविक्रमः क्रमेण जग्राह स पादयोर्दृढम् स तं समाविध्य सहस्रशः कपिर्महोरगं गृह्य इवाण्डजेश्वरः मुमोच वेगान् पितृतुल्यविक्रमो महीतले संयति वानरोत्तमः स भग्नबाहुरुकटीशिरोधरः क्षरन्न शृङ्निर्मथितास्थिलोचनः प्रभिन्नसन्धिप्रविकीर्णबन्धनो
हतः क्षितो वायुसुतेन राक्षसः महाकपिर्भूमितले निपीड्य तं चकार रक्षोऽधिपतेर्महद्भयम् महर्षिभिश्चक्रचरैर्महाव्रतैः समेत्य भूतैश्च स यक्षपन्नगैः सुरैश्च सेन्द्रैर्भृशजातविस्मयैः हते कुमारे स कपिर्निरीक्षितः निहत्य तं वज्रिसुतोपमं रणे कुमारमक्षं क्षतजोपमेक्षणम् तदेव वीरोऽभिजगामतोरणम् कृतक्षणकाल इव प्रजाक्षये इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे अक्षकुमारवधो नाम 47 सर्गः।